श्री व्यंकटेश स्तोत्र. हरि ओम. व्यंकटेशो वासुदेव प्रद्युम्नोमितविक्रमः संकर्षण अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपति कृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मदीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीराम रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्तगोविन्दो विष्णुर्व्यङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेत् नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णुर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्द त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः. श्रीकृष्णार्पणमस्तु. श्री व्यंकटेश स्तोत्र संपूर्णम्.